सर्वावस्थांगतोऽपि वा यस्मरेत् पुण्डरीकाक्षं पुण्डरीकाक्षाय नमः। शोभामानं महीयते संवत्सरं दीर्घायुः। हस्तौ प्रक्षाल्य आचम्य ओम आचम्य ओम अच्युताय नमः, ओम अनंताय नमः, ओम गोविंदाय नमः। हस्तौ च प्रक्षाल्य आचम्य अच्युताय नमः, ओम अनंताय नमः, ओम गोविंदाय नमः, ओम अनंताय नमः, ओम गोविंदाय नमः। ओम नारायणाय नमः, ओम माधवाय नमः, ओम गोविंदाय नमः, ओम विष्णवे नमः, ओम मधुसूदनाय नमः, ओम त्रिविक्रमाय नमः। भूतपिशाचाः एते भूमिभारकाः एते जामविरोधेन ब्रह्मकर्म समारभेत्। शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य धृतवक्त्राद्याः पारिषद्याः परश्वतं तमाश्रये। ओम तपः भोगं सत्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरो। शुभे शोभने मंगले मुहूर्ते पृथिव्यां जम्बूद्वीपे भरतखण्डे च काब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे कृष्णा गोदावर्योर्मध्यदेशे व्यवहारिकचान्द्रमाणेन प्रभवा ज्येष्ठ्यं वत्सराणां मध्ये स्वस्ति श्री शुभकृत्नाम संवत्सरे उत्तरादिने शिशिरऋतो माघमास शुक्लपक्षे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण शुभ एंटरटेनमेंट प्रथम चलनचित्र प्रारंभोत्सव समये भक्तस्य गोत्रोद्भवस्य चरुकूरि गरिबेल्ल गोत्रोद्भवस्य चरुकूरि वेंकटमोहन प्रसाद नामधेयश्चाधर्मपत्नी श्रीदेवी नामधेयायाः सकुटुम्बानां क्षेमायुरारोग्यैश्वर्याणाम् अभिवृद्ध्यर्थं मेडिपाल गोत्रोद्भवस्य विजयेन्द्र रेड्डी नामधेयश्च धर्मपत्नी दीप्ति नाम्न्याः सकुटुम्बानां च केएस मूर्तिनामः सकुटुम्बानां च वेन्नगंटि गोत्रोद्भवस्य यमुराज शौर्य सिंह नामधेयश्च सकुटुम्बानां च ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ प्रारंभोत्सव समय महागणाधिपति सर्वदेवता पूजा कलश आराधनं च करिष्ये। ओम कलशस्तमुखे विष्णु कंठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षोदधागरा सर्वे सप्तद्वीपा वसुन्धराः ऋग्वेदो यजुर्वेदः सामवेदोऽप्यधर्वणः अंगे चहिता सर्वे कलशाम्बुसमाश्रिताः। अभ्यर्चयेत् सर्वं विश्वाभूतान्यापप्राणावापजव आवो नमावो सम्राडापो विराडापस्वराडापच्छन्दागुष्यापो ज्योतिगुष्यापो यधोगुष्यापो सत्यमाप सर्वा देवता आपो भूर्भुवस्सुवराप ओम गोदावरी सरस्वती नर्मदे सिन्धु कावेरी देस्मिन् सन्निधिं कुरु। द्रव्याणि सम्प्रोक्ष्य
उद्दीप्य स्वजातवेदो भग्ननिर्जं मम पशोगस्समख्यमावहरीवनं च दिशो दिशा हिंसे जातवेदो गामस्वं जगत् अभिप्रदग्नागैः श्रियामा परिपादया ओ परमं पदकं सदा पश्यन्ति सूरयः दिवि वदिक्षुरादनौ प्रासो विपन्यवो जागृवान् तस्मिन्धते विष्णोर्यः परमं पदम् स्वजातवेदो भग्ननिर्जं मम पशोगस्समख्यमावहरीवनं च दिशो दिशा पुरुषं जगतो अभिप्रदज्ञागः श्रियामा परिपादया तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवि वदिक्षुरादनं तद्विप्रासो विपन्यवो जागृवान् सस्यमिन्धते विष्णोर्यः परमं पदम् ओम उद्दीप्य स्वजातवेदो भग्ननिर्जं मम पशोगस्समख्यमावहरीवनं च दिशो दिशा मानो हि हिंसे जातवेदो गामस्वं पुरुषं जगत् अभिप्रदज्ञागः श्रियामा परिपादया गणपति हवामहे कविं कवीनामुपमश्रवस्तमो ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिस्सीदसादनौ पतये नमः मादनं समर्पयामि मादनं समर्पयामि महागणाधिपतये नमः वाद्यों समर्पयामि मुखे आचमनीं समर्पयामि समयामि मयोपवस्सान ऊर्जे दधातना महेरणाय दक्षते योगशिवतमोरहस्तस्य भारतेनः उषधीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय द्रमधः जनयधा जनः समेत पश्यता सौभाग्यमस्यै दत्त्वा यादाः स्वं विपरेतना नित्यपुष्टाङ्गरीषणे सर्वभूतानां दामिहो बह्वये श्रियो ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम भालचन्द्राय नमः ओम गजाननाय नमः ओम वक्रतुण्डाय नमः ओम शूर्पकर्णाय नमः ओम हेरम्बाय नमः ओम स्कन्दपूर्वजाय नमः महागणाधिपतये नमः समर्पयामि भवेद्दिव्येनानागन्धैः सुगन्धितः आग्रेः सर्वदेवानां धूपोऽयं प्रतिगृह्यता ईप्यस्वजातवेदो भग्ननिर्जं मम पशोगस्समख्यमावहरीवनं च दिशो दिशा स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीं समर्पयामि उत्तराभोजनं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि श्रुधि हवमध्याजमुदया त्वामवस्युराचके ब्रह्मणा वन्दमानस्तदा सास्ते यजमानो हविर्भिः अयजमानो वरुणेह बोध्युर्जगं समानाय प्रमोधि पुण्डरीकाक्षाय नमः आवाहयामि स्थापयामि पूजयामि वीर्याणि प्रवोचम्यः पार्थिवानि ममेरजागो सजो अस्कभाजदुत्तरगो ततस्थं विदक्रमाणस्त्रेधो
विष्णोरराडमसि विष्णो पृष्ठमसि विष्णो श्यत्रे विष्णो स्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश नमो देवो न भूतो न भविष्यति स्थापयामि पूजयामि लक्ष्मीं क्षीरसमुद्रराडतनयां श्रीरङ्गधामेश्वरीं दासीभूतनमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सनिहितां वन्दे मुकुन्दप्रियाम् स्थापयामि पूजयामि वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युर्नमाम्यहम् विद्महे तीक्ष्णगुष्टाय धीमहि तन्नो नारसिंहः प्रचोदयात् आवाहयामि स्थापयामि पूजयामि अभिमुखीकरो मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मनं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि सलिलं सलीलं विश्वोकवक्त्रं जगदात्मजायाः आदाय तेनैव ददाहलङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् अवाहयामि स्थापयामि पूजयामि पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दधाङ्गुलं पुरुषः एवेदगोधर्मो यद्भूतं यच्च भव्यं उदामृतत्वस्येदानः यदन्नेन तिरोहते एदावानस्य महिमा अदोज्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वौ दैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामद शासनानधने अभि तस्मात् विराजजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाच्यो ग्रीष्मयुत्पश्चरर्थभिः सप्तास्यादन्परिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबद्धं पुरुषं पदो तो यज्ञं परिः प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयुजन्त साध्यार्हे स्वये तस्मात् यज्ञात् सर्वहुतः सम्भृतं बृहदाज्यं पदोगस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्रये तस्मात् यज्ञात् सर्वहुतः रुजः सामानि यज्ञिरे छन्दागुंसुजग्निरे तस्मात् यजस्तस्मात् जायत तस्मादश्वा अजायन्त एकेजो भयादतः गावो हरिग्निरे तस्मात् जाता अजावयः यत्पुरुषं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु गावो रूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरोदरस्येद्वैश्यः पद्भ्यागो शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अधोक्षजाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीवेंकटेशाय नमः ओम शेषाद्रिनिलयाय नमः ओम चतुर्गोचराय नमः ओम विष्णवे नमः ओम सदञ्जनगिरीशाय नमः ओम वृषाद्रिपतये नमः श्रीनिवास परब्रह्म ब्रह्मणे नमः पत्रपुष्पाणि समर्पयामि महालक्ष्मी अस्तु करिष्ये
प्रकृत्यै नमः ओम विकृत्यै नमः ओम विद्यायै नमः ओम सर्वभूतैकप्रदायै नमः ओम सिद्धायै नमः ओम विभूत्यै नमः ओम सुरभ्यै नमः ओम परमात्मिकायै नमः ओम वाचे नमः ओम पद्मालयायै नमः ओम पद्मायै नमः ओम कुचये नमः ओम स्वाहायै नमः ओम सुधायै नमः ओम धन्यायै नमः ओम हिरण्मयै नमः ओम लक्ष्म्यै नमः ओम नित्यपुष्टायै नमः ओम विभावर्यै नमः आदित्यै नमः ओम दित्यै नमः ओम दीप्तायै नमः ओम वसुधायै नमः ओम वसुधारिण्यै नमः ओम कमलायै नमः ओम कान्तायै नमः ओम क्षमायै नमः ओम क्षीरोदसम्भवायै नमः ओम अनुग्रहपरायै नमः ओम बुद्धये नमः ओम अनघायै नमः ओम हरिवल्लभायै ओम अशोकायै नमः ओम अमृतायै नमः ओम दीप्तायै नमः ओम लोकशोकविनाशिन्यै नमः ओम धर्मनिलयायै नमः ओम करुणायै नमः ओम लोकमात्रे नमः ओम पद्मप्रिय ओम पद्महस्तायै नमः ओम पद्माक्षै नमः ओम पद्मसुन्दर्यै नमः ओम पद्मोद्भवायै नमः ओम पद्ममुख्यै नमः ओम पद्मनाभप्रियायै नमः ओम रमायै नमः ओम पद्ममालाधरायै नमः ओम देव्यै नमः ओम पद्मिन्यै नमः ओम पद्मगन्धिन्यै नमः ओम पुण्यगन्धायै नमः ओम सुप्रसन्नायै नमः ओम प्रसादाभिमुख्यै नमः ओम प्रभायै नमः ओम चन्द्रवदनायै नमः चन्द्रायै नमः ओम चन्द्रसहोदर्यै नमः ओम चतुर्भुजायै नमः ओम चन्द्ररूपायै नमः ओम इन्द्रायै नमः ओम इन्दुशीतलायै नमः ओम आक्रान्तरण्यै नमः ओम पुष्यै नमः ओम शिवायै नमः ओम शिवकर्यै नमः ओम सत्यै नमः ओम विमलायै नमः ओम विश्वजनन्यै नमः ओम तुष्टयै नमः ओम दारिद्र्यनाशिन्यै नमः ओम प्रीतिपुष्करिण्यै नमः ओम शान्तायै नमः ओम शुक्लमाल्याम्बरायै नमः ओम श्रियै नमः ओम भास्कर्यै नमः ओम बिल्वदलयायै ओम वरारोहायै नमः ओम यशस्विन्यै नमः ओम वसुन्धरायै नमः ओम उदाराङ्गायै नमः ओम हरिण्यै नमः ओम हेममालिन्यै नमः ओम धनधान्यकर्यै नमः ओम सिद्धये नमः ओम श्रेणसौम्यायै नमः ओम शुभप्रदायै नमः ओम रूपवेशमगतानन्दायै नमः ओम वरलक्ष्मी नमः ओम वसुप्रदायै नमः ओम शुभायै नमः ओम हिरण्यप्राकाराय स्वततनयाय नमः ओम जयायै नमः ओम मंगलदेव्यै नमः ओम विष्णुवक्षस्थल विष्णुपत्नी नमः ओम सन्नाक्षी नमः ओम नारायण समाश्रितायै नमः ओम दारिद्र्यध्वंसिन्यै नमः ओम देव्यै नमः ओम सर्वोपद्रववारिण्यै नमः ओम नवदुर्गायै नमः ओम महाकाल्यै नमः ओम ब्रह्म विष्णु शिवात्मिकायै नमः संपन्नायै नमः ओम भुवनेश्वर्यै नमः लक्ष्मी नमः प्रार्चत प्रियमेधादो अर्चत अर्चन्दपुत्रका उदपुरन्न दुष्वर्चत अर्चत प्रार्चत पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशमो देवो न भूतो न भविष्यति आवाहयामि स्थापयामि पूजयामि धूपमाग्रापयामि भवेत् दिव्ये नानाग्रन्थैः सुसंवितः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् धूर्वधूर्वन्तं धूर्वतयोऽस्मान् धूर्वतितं धूर्वयं वयं धूर्वामस्मिन् देवानामसि प्रियमेधादो अर्चत अर्चन्दपुत्रका उदपुरन्न दुष्वर्चत अर्चत प्रार्चत ओम दीपे स्वजातवेदो भग्ननिरुधिं मम पशोस्मह्यमावह जीवनं च दिशो दिशा ॐ मानो हि गुंसे जातवेदो गामश्वं पुरुषं जगत् अभिप्रदज्ञागहि श्रियामा परिपादय ॐ तत्विष्णो परमं पदगुं सदा पश्यन्ति सूरयः दिवेव चक्षुरादधं तत्विप्रासो विपन्यवो जागृवान् सस्मिन्धते विष्णोर्यः परमं पदम् ॐ रं जगज्योतिरूपाय नमः समर्पयामि धूपमाग्रापयामि दीपं सन्दर्शयामि प्रार्थद प्रियमेधादो अर्चत अर्चन्दपुत्रका उदपुरन्न दुष्वर्चत अर्चत प्रार्चत अपानाय स्वाहा व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ओम ब्रह्मणे नमः मध्ये मध्ये पानीयं समर्पयामि उत्तराभूद्रं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि ताम्बूलं समर्पयामि कर्पूरमङ्गलनीराजनदीपं
సందర్శయామి. బ్రహ్మదో పూర్ణం దధాతి మధువ్యోసానీతి ఏకదా బ్రహ్మణముపహరతి ఏకదైవ ఇడమాన ఆయుస్తేజో దధాతి. కళ్యాణ నిధనే నిధరేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం. తనయాం శ్రీరంగదామేశ్వరీం దాసీభూత నమస్తదేవ వనితాం లోకైకదీపాంకురాం. శ్రీమన్మందకటాక్షలబ్ధ విభవ బ్రహ్మేంద్ర గంగాధర త్వాం త్రైలోక్య కుటుంబినీం సరసిజాం వందే ముకుంద ప్రియాం. జంభోజ్యం స్వరాజ్యం వైరాజ్యం పాలమేష్ట్యం రాజ్యం మహారాజ్యమాధిపత్యమయం సార్వభౌమ సర్వాయుషః ఆంధాతాత్పరార్థాత్ యాని కాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రణశ్యంతే ప్రదక్షిణవదే పదే. పాపోహం పాపకర్మాణం పాపాత్మా పాపసంభవః త్రాహి మాం కృపయా దేవా శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ. తస్మాత్ కారుణ్య భావేన రక్ష రక్ష జనార్దన. సమర్పయామి. మయజంత దేవాస్తాని ధర్మాణి ప్రథమాన్యాసన్నే తే హనాగం మహిమానః సృజన్తే ప్రభో సాధ్యా సంధి దేవాః శోభనార్థే క్షేమాయ పునరాగమనాయ చ. ప్లేట్ మళ్ళీ దానిలో విడిపూలు పోసి పెట్టేసుకో. రెడీ ఇగో బాబు ఇట్రా. ద్యోర్వరిణాంతరిక్షం మహిత్వా ఉపస్థేతే దేవ్యదితేజ్ఞమన్నాదమన్నాద్యాయాదధే. ఆయంగౌ పృష్ణిరక్రమేత సదన్మాతరం పునః పితరం చ ప్రయన్సువః. త్రిగుంశద్ధామవిరాజతి వాక్పతంగాయ శ్రియే ప్రత్యస్య వహద్యుభిః అస్య ప్రాణాదపానద్యంతశ్చరతి రోచనా వ్యక్షన్మహిషः సువః. యత్వా క్రుద్ధః పరో వపమన్యునాయతవర్త్యా సుకల్పమగ్నే తత్తవ పునస్త్వోద్దీపయామసి. యుక్తే మన్యుపరో తస్య పృథివీమనుదధ్వసే ఆదిత్యా విశ్వే తద్దేవా వసవశ్చ సమాభరన్. మేదినీ దేవీ వసుంధరా స్యాత్ వసుధా దేవీ వాసవీ. బ్రహ్మవచసః పితॄణాం శ్రోత్రం చక్షుర్మనః దేవీ హిరణ్యగర్భిణీ దేవీ ప్రసోవరీ. సదనే సత్యాయనే సీత సముద్రవతి సావిత్రీ అనో దేవీ మహ్యతే. మహోధరణే మహోద్యతిష్టతే శృంగే శృంగే యజ్ఞే యజ్ఞే విభీషణే. ఇంద్రవత్నే వ్యాపినీ ధరసిజ ఇహ వాయుమతి జలశయనీ. శ్రియం ధారాజా సత్యంతో పరిమేదిని సోపరిధత్తంగాయ విష్ణుపత్నీ మహీం దేవీ మాధవీ మాధవ ప్రియా. లక్ష్మీం ప్రియసఖీం దేవీం నమామ్యచ్యుత వల్లభా. ఓం యా ఫలినీర్యా అఫలా పుష్పాయాశ్చ పుష్పిణీ
बृहस्पति प्रदोधास्तानो मुञ्जन्त्वगुंहसः तद्विष्णोः परमं पदगुं तदा पश्यन्ति सूरयः दिवीव चक्षुराददौ तद्विप्रासो विपन्यवो जागृवां सस्यमिन्धते विष्णोर्यः परमं पदम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरयदस्वजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानः अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुहताम् कांसोऽस्मितां हिरण्यप्राकारामार्त्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये क्वये मनसः काममाकोतिं वादः सत्यमशीमहे पशूनां रूपमन्यस्य मयि श्रीयदां यशः कर्दमेन प्रजाभूतं ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रस्याग्निश्चराष्टो धारयतां ध्रुवन् ध्रुवेण हविषा कस्मै देवाधिब्रुवन् अयं च ब्रह्मणस्पतिः सुमुहूर्तोऽस्तु मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यता फलसिद्धिरस्तु तथास्तु
మేడం రా మేడం ఓకే సార్ రామా మేడం మున్నా మున్నా మీరు స్వామి అయిపోయింది